वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेषां प्रथमतः स्वागतं व्याहरामि। अहं एसएलपी आञ्जनेय शर्मा। अद्य अनिनस्मन् ग्रहणानि अर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति परिभाषाम् अध्यापयामि। तत्र आदौ पाठ्यांशस्य मुख्याः अंशाः एवं भवन्ति। परिभाषास्थपदानां विग्रहादिप्रदर्शन पूर्वकं परिभाषार्थकथनं, किमर्थम् एषा परिभाषा स्वीकृता, अनिनस्मन् ग्रहणानां प्रत्येकम् उदाहरणानि, अर्थवद्ग्रहणपरिभाषायाः अनित्यत्वेन सिद्धा इयं परिभाषा इति प्राचीनानां मतस्वरूपनिरूपणम्, इणश्रीध्वम् इति सूत्रे अंगग्रहणम् अर्थवद्ग्रहणपरिभाषायाः अनित्यतां ज्ञापयितुं न प्रभवति इति निरूपणम्, अनिनस्मन् ग्रहणान्यर्थवता इति परिभाषा भाष्यवार्तिकयोः उपनिबद्धा इति कथनम्, अनन्तरम् उपसंहारः। प्रपूर्वपाठे अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा द्वारा अस्माभिः ज्ञातं पाणिनिसूत्रेण यत्किंचित् शब्दमुच्चार्य यत्किंचित् कार्यं यदि विधीयते तत्कार्यम् अर्थवतः एव तस्य शब्दस्य भवति, न तु अनर्थकस्य इति। तेन प्रादुहोढोढ्येषैष्केषु इति वार्तिकं प्रऊढः प्रौढः इत्यत्रैव प्रवर्तते ऊढशब्दस्य अर्थवत्वात्, न तु प्रऊढवान् प्रोढवान् इत्यत्र, अत्र ऊढशब्दस्य अनर्थकत्वात् इति ज्ञातम् प्रपूर्वपाठे। तदनन्तरं पूर्वपाठे गौणमुख्ययोर्मुख्ये कार्यसम्प्रत्ययः इति परिभाषा द्वारा ज्ञातम् अर्थवद्ग्रहणपरिभाषया बोधितः अर्थः मुख्यार्थ एव न तु गौणार्थः। तेन राजश्वशुराद्यत् इति सूत्रविहितः यत् प्रत्ययः मुख्यश्वशुरबोधकादेव श्वशुरशब्दात् भवति, श्वशुर्यः इति भवति। यदि श्वशुरशब्दः श्वशुरसदृशार्थबोधकः गौणलाक्षणिकः तस्मात् यत्प्रत्ययो न भवति, किन्तु अत इ इति सूत्रेण इ प्रत्ययेव इति ज्ञातम्। इत्युक्ते अर्थवद्ग्रहणपरिभाषायाः कश्चन संकोचः पूर्वपरिभाषायां प्रदर्शितः। अद्य पाठे वयं ज्ञास्यामः क्वचित् सर्वथा अर्थरहितशब्देपि शास्त्रीयकार्यं भवति इति। इत्युक्ते अर्थवद्ग्रहणपरिभाषायाः अपवादभूतां परिभाषाम् अद्य ज्ञास्यामः। तादृश अर्थबोधिका परिभाषा अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति। तत्र परिभाषायां यानि पदानि सन्ति तेषां विग्रहादिप्रदर्शनपूर्वकम् अर्थम् उक्त्वा अनन्तरं परिभाषार्थं बोधयामि। प्रथमतः अनिनस्मन् ग्रहणानि इति पदस्य विवेचनं क्रियते। अन्च, इन्च, अस्च, मञ्च, अन्, इन्, अस्, मनः तेषां ग्रहणं यैः तानि अनिनस्मन् ग्रहणानि। अनिनस् अन्, इन्, अस्, मन् बोधकानि अल्लोपोनः इन्हन् पूषार्यम्णांशौ अत्वसन्तस्य च धातोः मनः इत्यादि सूत्रस्थानि अन्, इन्, अस्, मन् पदानि इति तस्य अर्थः। अनन्तरम् अर्थवता अनर्थकेन इत्यत्र प्रकृत्यादित्वात् अभेदे तृतीया।
तथा च प्रकृत्या चारुः इत्यत्र प्रकृत्यादित्वात् तृतीयायां प्रकृतिः चारुः इति यथा बोधो भवति एवमेव अर्थवता अनर्थकेन अनिनस्मन् ग्रहणानि इत्यत्र प्रकृत्यादित्वात् अभेदे तृतीयायाम् अर्थवन्ति अनर्थकानि च अनिनस्मन् ग्रहणानि अनिनस्मन् पदानि इत्यर्थः लभ्यते। अनन्तरं तदन्तविधिम् इत्यस्य अर्थं पश्यामः। ते अन्ताः येषां तानि तदन्तानि। ते नाम अनिनस्मन् अन् इन् अस् मनः अन्ताः अन्तावयवाः येषां तानि तदन्तानि। तेषु विधिः विधिः नाम विधीयमानं कार्यम्। अनिनस्मन् अन्तशब्देषु विधीयमानं कार्यम् इत्यर्थः। अनन्तरं प्रयोजयन्ति इत्यत्र निच् दृश्यते। सामान्यतः निच् प्रयोजकव्यापारं बोधयति, परन्तु अत्र निच् न प्रयोजकव्यापारार्थकः, किन्तु निवृत्तप्रेषणाद्धातोः प्राकृतेऽर्थे निजुच्यते इति न्यायेन स्वार्थमात्रं बोधयति अत्रत्य निच् प्रत्ययः। तथा च प्रयोजयन्ति इत्यस्य प्राप्नुवन्ति इत्यर्थः। तथा च सम्पूर्णपरिभाषायाः अर्थः एवं भवति। अन् इन् अस् मन् पदानि अर्थवन्ति वा भवन्तु अनर्थकानि वा भवन्तु तानि अंगस्य इत्यादीनां विशेषणानि भूत्वा तदन्तस्य संज्ञां प्राप्नुवन्ति। इत्युक्ते तदन्तस्य बोधकाः भवन्ति इत्यर्थः लभ्यते। येन विधिस्तदन्तस्य इति सूत्रस्थत्वात् एवं अर्थः वक्तुं शक्यते। अन्यथापि अर्थः भवति अनिनस्मन् ग्रहणानि अर्थवन्ति अनर्थवन्ति च तदन्तसम्बन्धि कार्यं प्राप्नुवन्ति इत्यपि अर्थः वक्तुं शक्यते। परन्तु उभयथापि अर्थे भेदः कोऽपि न भवति। किमर्थम् एषा परिभाषा इति प्रथमतः किमर्थम् एषा परिभाषा कथं सिद्धा इति प्रथमतः किञ्चित् विचारयामः। तत्तत् सूत्रस्थानि अन् इन् अस् मन् रूपाणि शब्दस्वरूपाणि अर्थवन्ति अनर्थकानि इति च द्वेधा लभ्यन्ते। पाणिनीयशास्त्रविहितं कार्यम् अर्थवच्छब्दे एव भवति न तु अनर्थके इति बोधितं पूर्वम् एव अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषया। तथा च येन विधिस्तदन्तस्य इति सूत्रविहिता तदन्तसंज्ञा अर्थवत्सु अन् इन् अस् मन् पदेष्वेव लभ्यते न तु अनर्थकेषु। एवं स्थिते अनर्थकानामपि अन् इन् अस् मन् इत्येतेषां तदन्तसंज्ञासिद्धये तद्वारा तदन्तसम्बन्धि कार्यसिद्धये च इयं परिभाषा येन विधिस्तदन्तस्य इति सूत्रे भाष्ये वचनरूपेण पठिता। अर्थात् इयम् अर्थवद्ग्रहणपरिभाषायाः अपवादभूता बाधिका इति च फलति। इदानीम् अन् इन् अस् मन् इत्येतेषाम् अर्थवताम् अनर्थकानां च उदाहरणानि एकैकशः परिशीलयामः। तत्र प्रथमतः अन् विषये अल्लोपोनः इति सूत्रे अन् इति शब्दः निर्दिष्टः। सः अन् शब्दः अर्थसहितः अर्थरहितश्च इति द्वेधा समुपलभ्यते। राजन् इत्यादि शब्देषु विद्यमानः अन् शब्दः अर्थसहितः। कथमिति चेत् राजते इति विग्रहे राजधातोः कनिन् यु वृषि तक्षि राजि धन्वि द्यु प्रतिदिवः इति उणादिसूत्रेण कर्तृर्थे कनिन् प्रत्यये कृते निष्पन्नः राजन् शब्दः। कनिन् प्रत्यये अन् इत्येव अवशिष्यते। अतः अत्र
राजन् शब्दे विद्यमानः अन्शब्दः अर्थवान्। अनन्तरं सामन् इत्यादि शब्देषु विद्यमानः अन्शब्दः अर्थरहितः। कथमिति चेत् सो धातोः सर्वधातुभ्यो मनिन् इति उणादिसूत्रेण मनिन् प्रत्यये कृते निष्पन्नः सामन् शब्दः। सामन् शब्दे अन्शब्दः अनर्थकः। कुतः? मन् रूप प्रत्यय एकदेश रूपत्वात् तत्रस्थस्य अनः। इदानीम् अल्लोपोनः इति सूत्रं प्रतिलक्ष्यं लक्षणोपप्लवः अथवा प्रतिलक्ष्यं लक्षणस्य आवृत्तिः इति नियमेन अर्थवत् अनर्थक अन्शब्द विषयकतया आवर्तते। तथा च यदा अर्थवद् अन्विषयकतया अल्लोपोनः इति सूत्रम् आवर्तते तत्र अन् इत्यनेन येन विधिस्तदन्तस्य इति सूत्रेण तदन्तं बोध्यते एव। तथा च तत्सूत्रं बोधयति अन्नन्तं भसमुज्ञकं यदङ्गं तदवयवस्य अनः अकारस्य लोपो भवति इति। ततश्च राजन् शब्दात् तृतीया विभक्तौ एकवचने टाप् प्रत्यये राजन् आ इति स्थिते अत्र सार्थक अन्नन्तत्वात् तत्र अनः अकारस्य लोपो भवति राज्ञा इति रूपं सिद्ध्यति। एवमेव निरर्थक अन्शब्द विषयकतया आवृत्ते अल्लोपोनः इति सूत्रे अन्शब्दोऽपि तदन्तं बोधयति। तेन सामन् शब्दात् तृतीयैकवचने टाप् प्रत्यये सामन् आ इति स्थिते अत्र निरर्थक अन्शब्दान्ते अपि अनः अकारस्य लोपो भवति साम्ना इति रूपं सिद्ध्यति। इदानीम् इन् प्रत्यय विषये पश्यामः। इन् हन् पूषार्यम्णांशौ इति सूत्रे इन् शब्दः निर्दिष्टः। एवं इन् हन् पूषार्यम्णाम् इति अनुवृत्ति सहितं शौच इति सूत्रं वर्तते। तत्र उभयत्रापि इन् शब्दः सार्थकः निरर्थकश्च इति द्वेधा लभ्यते। अनयोः उभयोरपि इन् शब्दयोः इन् हन् पूषार्यम्णांशौ इति सूत्रे इन् शब्देन ग्रहणं भवति। इत्युक्ते अर्थवतः अनर्थकस्य च इन् शब्दस्य तत्तत् सूत्रे इन् शब्देन ग्रहणं भवति। ततश्च उभय विषयकतया इन् हन् पूषार्यम्णांशौ इत्यादि सूत्रम् आवर्तते। तत्र उभयत्रापि तदन्तविधिर्भवति। तेन दण्डिन् सु इत्यत्र इन् हन् पूषार्यम्णाम् इति अनुवृत्तिसहितेन शौच इत्यनेन सार्थक इन्नन्ते दण्डिन् शब्दे दीर्घः भवति। एवमेव वाग्मिन् सु इत्यत्र निरर्थक इन् शब्दान्ते वाग्मिन् शब्दे अपि शौच इति सूत्रेण उपधादीर्घः भवति। वाग्मिन् शब्दे इन् कथं निरर्थकः इत्युक्ते वाचो ग्मिनिः इति सूत्रेण वाक्शब्दात् ग्मिनि प्रत्यये कृते निष्पन्नः वाग्मिन् शब्दः। तत्र ग्मिन् प्रत्यय एव अर्थवान्। तत्र एकदेशः इन् तु निरर्थकः। अतः तत्र अनर्थकस्यापि इनः ग्रहणात् शौच इति सूत्रेण उपधादीर्घः भवति। एवं दण्डिन् औ वाग्मिन् औ इति उभयत्रापि सार्थक इन्नन्तस्थले निरर्थक इन्नन्तस्थलेपि इन् हन् पूषार्यम्णांशौ इति सूत्रेण उपधादीर्घ नियमः उपधादीर्घ निषेधः उभयत्रापि भवति। तेन तत्र सर्वनामस्थाने च असम्बुद्धौ इति सूत्रेण उपधादीर्घे दण्डिन् औ इत्यत्र उपधादीर्घ निषेधः भवति। तेन दण्डिनौ वाग्मिनौ इत्येव भवति। तत्र दीर्घो न भवति।
उभयत्रापि इन्हन् पूषार्यम्णांशौ इति सूत्रेण उपधादीर्घ निषेधात्। एवं यशस्विन् इत्यादावपि। अतएव सिद्धान्तकौमुद्याम् उक्तं यशस्विन् इति विन् प्रत्यये इनः अनर्थकत्वेपि इन्हन् इत्यत्र ग्रहणं भवत्येव। अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति वचनात् इति उक्तम्। यदि एषा परिभाषा न स्यात् तत्र निरर्थक इन् अन्त वाग्मिन् शब्दे अर्थवद्ग्रहण परिभाषया उपधादीर्घ नियमः न स्यात्। अस्प्रत्यय विषये अथवा अस् शब्द विषये उदाहरणं पश्यामः। अत्वसन्तस्य च धातोः इत्यत्र अस् शब्दः निर्दिष्टः, सोऽपि अर्थवान् निरर्थकश्च इति द्वेधा समुपलभ्यते। तत्र पयगतौ इत्यस्मात् धातोः सर्वधातुभ्यः असुन् इति उणादिसूत्रेण असुन् प्रत्यये पयशब्दः सम्भवति, अथवा पीङ्पाने इत्यस्मात् धातोः तेनैव सूत्रेण असुन् प्रत्यये धातोः गुणे अयादेशे पयस् इति सिद्ध्यति। अत्र अस् सार्थकः। अतः सुन्दरं पयः यस्य सः अथवा सुष्ठु पयः यस्य सः सुपयाः कूपः अथवा सुपयाः निर्झरः इत्यादौ विद्यमानः अस् शब्दोऽपि सार्थक एव। अनन्तरं सृधातोः सृरीभ्यां तुड्च इति उणादिसूत्रेण अस् प्रत्ययः तस्य तुडागमश्च भवति। सृ तस् सृ तु अस् इति स्थिते धातोः उकारस्य गुणे स्रोतस् इति भवति। अत्र अस् निरर्थकः। कुतः? आगम समवधाने तद्रहित प्रत्ययमात्रस्य अर्थवत्वं न भवति इति नियमः। अतः सुष्ठु स्रोतः यस्य सः सुस्रोताः निर्झरः इत्यत्रापि तस् घटकः अस् निरर्थक एव। एवं सार्थकः निरर्थकश्च यः अस् तदुभयविषयकतया अत्वसन्तस्य च धातोः इति सूत्रम् आवर्तते। आवृत्तयोः द्वयोरपि सूत्रयोः अस् शब्देन तदन्तं गृह्यते प्रकृतपरिभाषा बलात्। ततश्च सार्थक असन्ते सुपयस् सुपयाः इत्यत्र यथा अत्वसन्तस्य च धातोः इति सूत्रेण उपधादीर्घः भवति, तथैव निरर्थक असन्ते सुस्रोतस् सुस्रोताः इत्यत्रापि उपधादीर्घः भवति प्रकृतपरिभाषा बलात्। अन्यथा अर्थवद्ग्रहणपरिभाषया सुस्रोताः इत्यत्र असः उपधादीर्घः वार्येत। इदानीं मन् विषये पश्यामः। मनः इति सूत्रे निर्दिष्टः मन् शब्दोऽपि द्वेधा सम्भवति, अर्थवान् निरर्थकश्चेति। तथा हि सुष्ठु शृणाति इति विग्रहे सुपूर्वकात् श्रूधातोः आतो मनिन् क्वनिब् वनिपश्च इति सूत्रानन्तरवर्तिना अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण मनिन् प्रत्यये नेड्वशीकृति इति इडागमनिषेधे धातोः ऋकारस्य गुणे अर् इत्यादेशे स्वादिकार्येषु च कृतेषु सुशर्मा ब्राह्मणी इति रूपं भवति। अत्र मन् प्रत्ययः कर्त्रर्थे विहितः इति कृत्वा अयं सार्थकः। पृथोः भावः इत्यर्थे पृथ्वादिभ्य इमनिज्वा इति सूत्रेण इमनिच् प्रत्यये कृते रऋतो हलादेर्लघोः इति सूत्रेण पृथुशब्दे ऋकारस्य रादेशे प्रथु इमन् इति जाते टेः इति सूत्रेण पृथुशब्दे टेः लोपे स्वादिकार्येषु कृतेषु
प्रतिमा इति शब्दः निष्पद्यते। अनन्तरं सुष्ठु प्रतिमा यस्या सा इति विग्रहे सुशब्देन सह प्रथिमं शब्दस्य बहुव्रीहि समासे कृते सुप्रथिमा कुंभी इति शब्दः निष्पद्यते। अत्र इमनिच् प्रत्ययः अर्थवान्। इमनिच् प्रत्यये विद्यमानः यः मन् शब्दः स तु निरर्थकः प्रत्यय एकदेशत्वात्। एवं सार्थकः निरर्थकश्च यः मन् शब्दः तदुभयविषयकतया मनः इति सूत्रम् आवर्तते। आवृत्तयोः द्वयोरपि सूत्रयोः मन् शब्देन तदन्तं गृह्यते प्रकृतपरिभाषाबलात्। ततश्च यथा सार्थकमन्नन्ते सुशर्मा ब्राह्मणी इत्यत्र मनः इति सूत्रेण ङीब् निषेधो भवति, तथैव निरर्थकमन्नन्ते सुप्रथिमा इत्यत्रापि मनः इति सूत्रेण ङीब् निषेधः भवति प्रकृतपरिभाषाबलात्। अन्यथा अर्थवद्ग्रहणपरिभाषया सुप्रथिमन् शब्दे ङीब् निषेधः वार्येत, ततश्च ऋन्नेभ्यो ङीप् इति ङीप् प्रवर्तेत, एतत् अनिष्टं भवेत्। अतः एतादृश अनिष्टवारणाय पूर्वोक्त प्रयोजन संपत्तये च अनिनस्मन् ग्रहणानि अर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इत्यादि परिभाषा अत्र शास्त्रे स्वीकृता। इयं परिभाषा येन विधिस्तदन्तस्य इति सूत्रे वचनरूपेण पठिता इति पूर्वमुक्तं। तत् किमर्थम्? अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः अनित्यत्वेन सिद्धा इयं परिभाषा। अर्थवद्ग्रहणपरिभाषायाः अनित्यत्वञ्च इणश्रीध्वं लुङ्लिटान् ध्वोङ्गात् इति सूत्रस्थेन अंगात् इति पदेन ज्ञाप्यते इति केचित् प्राचीनाः वदन्ति। तेषाम् आशयं पश्यामः। प्रथमतः तत्र अंगग्रहणं किमर्थं कृतम् इति चेत् परिवेविषीध्वम् इत्यत्र ढत्ववारणार्थं कृतम्। इदानीं तत्र प्रक्रियादर्शने अस्माभिः स्पष्टं ज्ञायते। परि इत्युपसर्गपूर्वकात् विषधातोः जुहोत्यादिस्थात् आत्मनेपदिनः विधिलिङि मध्यमपुरुषे बहुवचने ध्वं प्रत्यये विष् ध्वम् इति स्थिते कर्तरि शपि तस्य जुहोत्यादिभ्यः श्लुः इति सूत्रेण शलौ अर्थात् लोपे, श्लौ इति सूत्रेण धातोः द्वित्वे, अभ्यासस्य हलादिशेषे, निजान्तयाणां गुणश्लौ इति सूत्रेण अभ्यासस्य गुणे एकारे, वेविष् ध्वम् इति स्थिते लिङ्गसीयुटु इति सूत्रेण ध्वं प्रत्ययस्य सीयुडागमे, लिङ्गस्य लोपोदञ्चस्य इति सूत्रेण सकारस्य लोपे, सीय् इत्यत्र यकारस्य लोपोव्योर्वली सूत्रेण लोपे, परिवेविष् ईध्वम् परिवेविषीध्वम् इति प्रक्रिया भवति। अत्र इणश्रीध्वम् इति सूत्रे यदि अंगग्रहणं न भवति तदा अर्थः कः भवेत्? इणः परेषां शीध्वं लुङ् लिटां धस्य मूर्धन्यादेशः स्यात् इति। इदानीं परिवेविषीध्वम् इत्यत्रापि वेवि इत्यत्र इण् वर्तते, ततः परः शीध्वं शब्दः अस्ति, तत्रापि ढत्वं प्राप्नोति। तद्वारणार्थं सूत्रे अंगात् इति पदं निवेशितं पाणिनिना। तथा च इदानीम् अंगात् इति पदे निवेशिते सूत्रार्थः कथं भवति? इण्णन्तात् अंगात् परेषां
शीध्वं लुङ्लिटां धस्य मूर्धन्यादेशो भवति इत्यर्थः सम्पद्यते। इदानीं परिवेविशीध्वम् इत्यत्र इण्णन्तं यत् वेवि इति तस्य अङ्गसंज्ञा नास्ति। अंगसंज्ञा कस्य वर्तते? परिवेविष् इत्यस्य अथवा वेविष् इत्यस्य अंगसंज्ञा अस्ति, तत् इण्णन्तं न भवति। अतश्च इण्णन्ताङ्गात् परत्वाभावात् शीध्वं शब्दे धकारस्य ढकारादेशः वार्यते। अतश्च परिवेविशीध्वम् इत्यत्र शीध्वं शब्दे धकारस्य ढत्ववारणार्थम् अंगग्रहणं कृतम् इति अंगग्रहणस्य प्रयोजनम् उच्यते सामान्यतः। परन्तु एतत् प्रयोजनं प्रकारान्तरेणैव सिद्ध्यति, तदर्थम् अंगग्रहणं नावश्यकम् इति ते उपपादयन्ति प्राचीनाः। कथमिति चेत् इणशीध्वम् इति सूत्रे शीध्वं शब्दः अर्थवान् अर्थरहितश्च द्वेधा सम्भवति खलु, तथा सति अर्थवद्ग्रहणेनानर्थकस्य ग्रहणम् इति परिभाषया अर्थवतः शीध्वं शब्दस्यैव शीध्वं शब्देन ग्रहणं भवति, तथा च अर्थवतः शीध्वं शब्दस्य ग्रहणे कृते यत्र कृषीध्वम् इत्यादौ शीध्वं शब्दः अर्थवान् भवति, तत्रैव ढकारादेशो भवति। इदानीं परिवेविशीध्वम् इत्यत्र शीध्वं शब्दस्तु निरर्थकः। कुतः? वेविष् इत्यत्र प्रकृतिसम्बन्धि षकारेण साकम् ईध्वम् इति प्रत्ययस्य योजने निष्पन्नः शीध्वं शब्दः। अयन्तु न केवलं प्रकृतिः नापि प्रत्ययः, प्रकृत्येकदेशसहितः प्रत्ययः, अतश्च सः निरर्थकः। अत्र निरर्थकत्वात् अर्थवद्ग्रहणपरिभाषया एतादृश शीध्वं शब्दस्य ग्रहणमेव न भवति इति कृत्वा परिवेविशीध्वम् इत्यत्र इणशीध्वम् इति सूत्रेण ढत्वा न भवति। अतश्च अंगग्रहणं विनापि अर्थवद्ग्रहणपरिभाषयैव ढत्वं वार्यते। तर्हि तत् किमर्थम् अंगग्रहणं कृतम्? एतदङ्गग्रहणं व्यर्थं भवति। व्यर्थं सत् ज्ञापयति अर्थवद्ग्रहणपरिभाषा अनित्या इति। एवम् अनित्यत्वे ज्ञापिते कदाचित् निरर्थकशीध्वं शब्देपि इणशीध्वम् इति सूत्रेण ढत्वं भवति, तथा सति परिवेविशीध्वम् इत्यत्र निरर्थकशीध्वं शब्देपि ढत्वं प्राप्नोति इति कृत्वा तद्वारणार्थं कृतम् अंगादिति पदं चरितार्थम्। अन्यत्र फलं तु अन् इन् अस् मन् ग्रहणेषु निरर्थकेष्वपि अर्थवद्ग्रहणपरिभाषायाः अनित्यत्वात् येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिप्राप्तिः। अतश्च अर्थवद्ग्रहणपरिभाषायाः अनित्यत्वेनैव सिद्धा इयम् अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति परिभाषा न तु वाचनिकी इति तेषाम् अभिप्रायः। परन्तु प्रकृतग्रन्थकारः इत्युक्ते परिभाषेन्दुशेखरकारः नागेशः मन्यते इणश्रीध्वम् इति सूत्रे अंगग्रहणम् अर्थवद्ग्रहणपरिभाषायाः अनित्यतां ज्ञापयितुं न प्रभवति, किन्तु विभाषेटः इति सूत्रे इव इणश्रीध्वम् इति सूत्रेपि निरर्थक एव शीध्वं गृह्येत इति भ्रमवारणार्थम् अंगग्रहणं कृतम् इति मन्यते प्रकृतग्रन्थकारः। तस्य अयम् अभिप्रायः इणश्रीध्वं लिङ्लिटान् धोङ्गात् इति अनन्तरसूत्रं विभाषेटः इति, अस्मात् शीध्वं लुङ्लिटाम् इति तत्रापि अनुवर्तते। ततश्च विभाषेटः इति सूत्रस्य अर्थः एवं भवति, इणः परः यः इट् ततः परेषां शीध्वं लुङ्लिटां धस्य वा मूर्धन्यादेशः ढकारः भवति इति
तस्य अर्थः। तस्य उदाहरणम् ऐषीध्वम् ऐषीढ्वम् इत्यादीनि। तस्य उदाहरणम् ऐषीढ्वम् ऐषीध्वम् इत्यादि। तत्र अयधातोः आत्मनेपदिनः आसिषि लिङि मध्यमपुरुषे बहुवचने ध्वं प्रत्यये ऐ ध्वम् इति स्थिते लिङ्गस्सीयिटु इति ध्वं प्रत्ययस्य स्यूडागमे तस्य इडागमे अनन्तरम् ऐ इ सीय् ध्वम् इति स्थिते यकारस्य लोपोव्योर्वलीति सूत्रेण लोपे ऐ इसी ध्वम् इति जाते सस्य षत्वे ऐ इ शीध्वम् इति स्थिते अत्र ऐ इत्यत्र यकारः इन् ततः परः इट् इत्युक्ते इ शीध्वम् इत्यत्र इडागमः ततः परः शीध्वं शब्दः तस्य अवयवः यः धकारः तस्य विभाषेटः इति सूत्रेण वा ढकारो भवति तेन ऐषीढ्वम् इति एकं रूपं मूर्धन्यादेश अभावपक्षे ऐषीध्वम् इति द्वितीयरूपं भवति इति स्थितिः। इदानीं विभाषेटः इति सूत्रे शीध्वं शब्दः अनुवृत्त्या लब्धः शीध्वं शब्दः सर्वथा निरर्थक एव लभ्यते न तु कदापि सार्थकः। कुत इति चेत् इणः परः यः इट् इत्युक्ते इडागमः आ इडागमः कस्य भवति सीध्वम् इत्यस्यैव भवति। इडागम समवधाने आगमि मात्रस्य अर्थो नास्ति आगम विशिष्टस्यैव अर्थवत्वम् आगम समवधाने आगम प्राग्वर्तिनः आगमरहितस्य अर्थो न भवति। ततश्च विभाषेटः इति सूत्रे सर्वथा शीध्वं शब्दः निरर्थक एव लभ्यते न कदापि सार्थकः। इदानीम् इणशीध्वम् इति सूत्रात् अत्र अनुवृत्तः शीध्वं शब्दः निरर्थकः तत्र तु सार्थकः इति यदि उच्येत तर्हि शब्दाधिकारः आश्रयणीयः। शब्दाधिकाराश्रयणं गुरुभूतम् अतः अर्थाधिकारः एव आश्रयितव्यः। अर्थाधिकाराश्रयणम् इति चेत् उभयत्रापि निरर्थक एव शीध्वं शब्दः। इणशीध्वम् इति सूत्रे विभाषेटः इति सूत्रे च यः शीध्वं शब्दः श्रूयते सः निरर्थक एव इति स्वीकर्तव्यं। तदा यदि स्वीक्रियते परिवेविशीध्वम् इत्यत्र शीध्वम् इति निरर्थकः इति कृत्वा अर्थवद्ग्रहणपरिभाषया ढत्ववारणं भवति भवदुक्तरीत्या परन्तु व्यतिशीध्वम् इत्यत्र सार्थके शीध्वं शब्दे धस्य धकारस्य ढत्ववारणं न भवति। व्यतिशीध्वम् इत्यत्र शीध्वं शब्दः सार्थकः तत्र धकारस्य ढत्ववारणम् अर्थवद्ग्रहणपरिभाषया कर्तुं न शक्यते यतः अत्र शीध्वं शब्दः सार्थकः। तर्हि अयं कथं सार्थकः इति प्रक्रियादर्शनेन अस्माभिः ज्ञातुं शक्यते। इदानीं वि अति इत्युपसर्गद्वयपूर्वकात् असधातोः विधिलिङि कर्तरिकर्मव्यतिहारे इति सूत्रेण आत्मनेपदे मध्यमपुरुषबहुवचने ध्वं प्रत्यये व्यति अस् ध्वम् इति स्थिते लिङ्गस्सीयिटु इति सूत्रेण ध्वं प्रत्ययस्य सीयुडागमे तत्र सी इति अवशिष्यते व्यति अस् सीय् ध्वम् इति स्थिते सीयुटः सकारस्य लिङ्गस्सलोपो नञ्चस्य इति सूत्रेण लोपः यकारस्य
लोपो व्योर्वलि इत्यनेन लोपः तथा च व्यति अस् ईध्वम् इति भवति। श्नसोरल्लोपः इति सूत्रेण असधातोः अकारस्य लोपः भवति। न च व्यति सु ईध्वम् इति भवति। अत्र सकारः धातुसम्बन्धी अवशिष्टः सकारः तस्य उपसर्गप्रादुर्भ्याम् अस्तिर्यच्परः इति सूत्रेण षकारादेशो भवति। तथा च व्यति शीध्वम् इति रूपं सम्पद्यते इति स्थितिः। तत्र शीध्वं शब्दः अर्थवान् कुतः प्रकृतिप्रत्ययसमुदायरूपत्वात्। सकारः धातुसम्बन्धी प्रकृतितः सकारमात्रम् अवशिष्टम् ईध्वम् इति प्रत्ययः उभयोर्मेलनेन शीध्वम् इति जातम् अतः प्रकृतिप्रत्ययसमुदायरूपत्वात् अयं सार्थकः। परिवेविशीध्वम् इत्यादौ तु शीध्वं निरर्थकः। तत्र वेविष् इति धातुसम्बन्धिषकारेण सहितः ईध्वं प्रत्ययः अतश्च प्रकृत्येकदेशसहितत्वात् तत्र शीध्वं शब्दः निरर्थकः। परन्तु व्यतिशीध्वम् इत्यत्र शीध्वं शब्दः प्रकृतिप्रत्ययसमुदायरूपत्वात् सार्थकः इति इदानीं स्पष्टमेव। तत्र इणश्रीध्वं लिङ्लिटां ध्वोङ्गात् इति सूत्रे यदि अङ्गात् इति पदं नास्ति तदा इणः परेषां शीध्वं लुङ्लिटां धस्य मूर्धन्यादेशः इत्येव अर्थं भवति। तथा च व्यति शीध्वम् इत्यत्र इणः व्यति इत्यत्र इकारः इण् ततः परः शीध्वं शब्दः तत्र धकारस्यापि षत्वं भवेत्। परन्तु अत्र अर्थवद्ग्रहणपरिभाषा न प्रवर्तते यतोहि अयम् अर्थवान् इति हेतोः। अतः अर्थवद्ग्रहणपरिभाषया व्यतिशीध्वम् इत्यत्र सार्थकशीध्वं शब्दावयवधकारस्य षत्ववारणं न भवति। एतद्वारणार्थम् इणश्रीध्वं लुङ्लिटां ध्वोङ्गात् इति सूत्रे अङ्गादिति पदम् अपेक्षितं। यदा क्रियते तदा अर्थः कथं भवति? इण्णन्तादङ्गात् परेषां शीध्वं लुङ्लिटां धस्य मूर्धन्यादेशः इत्यर्थः भवति। इदानीम् अत्र व्यति इति परिवेवि शीध्वम् इत्यत्र वेवि इति इण्णन्तभागः भवति परन्तु तस्य अङ्गसंज्ञा नास्ति। अतः ततः परस्य शीध्वं शब्दे विद्यमानस्य धकारस्य ढत्वं न भवति। अतः अङ्गग्रहणे कृते परिवेविशीध्वम् इत्यत्रैव व्यतिशीध्वम् इत्यत्रापि ढत्ववारणं भवति अन्यथा तु न भवति। अतः तत्र इणश्रीध्वं लुङ्लिटां ध्वोङ्गात् इति सूत्रे अङ्गग्रहणस्य प्रयोजनम् अस्ति इति कृत्वा सति प्रयोजने ज्ञापकत्ववर्णनं नैव सम्भवति। अतः अनिनस्मन् ग्रहणान्यर्थवता चानर्थकेन च तदन्तविधिं प्रयोजयन्ति इति परिभाषा अर्थवद्ग्रहणपरिभाषायाः अनित्यत्वज्ञापनमूलिका अनित्यत्वज्ञापनसिद्धा इति वक्तुं न शक्यते। अतः इयं परिभाषा वाचनिकी एव इति प्रकृतग्रन्थकाराशयः। अतएव तेन उक्तं विभाषेट इत्यत्रैव अत्रापि शीध्वं निरर्थकः इति भ्रमवारणार्थम् अत्र अङ्गग्रहणम् इति परे इति ग्रन्थकृता उक्तम्। अनिनस्मन् ग्रहणान्यर्थवता इति परिभाषा भाष्यवार्तिकयोः उपनिबद्धा इति इदानीं पश्यामः। येन विधिस्तदन्तस्य इति सूत्रे अंगाधिकारे येन विधिरिति सूत्र प्रयोजन प्रतिपादनावसरे वार्तिककृता उक्तम् अनिनस्मन् ग्रहणानि च इति।
तत्र भाष्ये उक्तम् अनिनस्मन् ग्रहणान्यर्थवता चानर्थकेन च तदन्तविधिं प्रयोजयन्ति इति। अस्य सन्दर्भस्य अयमर्थः। यतः येन विधिस्तदन्तस्य इति सूत्रे वार्तिकरूपेण इयं परिभाषा दृश्यते, ततः येन विधिस्तदन्तस्येति सूत्रस्य अर्थः अपि ज्ञातव्यः। तस्य अर्थः तु अस्माभिः पूर्वं ज्ञातमेव, विशेषणं तदन्तस्य संज्ञा स्यात् इति। विशेषणञ्च द्विविधम् उपलभ्यते, वर्णरूपं वर्णसमुदायरूपञ्च इति। वर्णसमुदायरूपं विशेषणञ्च पुनः द्विविधं लभ्यते, अर्थसहितवर्णसमुदायरूपम् अर्थरहितवर्णसमुदायरूपञ्च इति। तत्र वर्णरूपविशेषणं येन विधिस्तदन्तस्य इति सूत्रेण तदन्तं बोधयति। यथा अत इ इत्यत्र अत इति वर्णरूपं विशेषणं प्रातिपदिकात् इत्यस्य। अतः तत्र तदन्तविधिर्भवति, अदन्तात् प्रातिपदिकात् इ प्रत्ययः इत्यर्थः तत्र लभ्यते। एवम् अर्थसहितवर्णसमुदायरूपं विशेषणञ्च तदन्तं बोधयति। यथा जराया जरसंज्ञतरस्याम् इत्यादि। तत्र जरायाः इति अङ्गस्येत्यस्य विशेषणं, परन्तु जरायाः इति अर्थसहितवर्णसमुदायरूपं शब्दस्वरूपं। तेन येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः लभ्यते। तथा च जराशब्दान्तस्याङ्गस्य जरसादेशः इत्यर्थः तत्रापि लभ्यते। निरर्थकवर्णसमुदायात्मकं विशेषणं तु तदन्तं न बोधयति। तत्र इन्हन् पूषार्यम्णांशौ इत्यत्र हन् शब्दः द्विधा संभवति, अर्थवान् हन् शब्दः अनर्थकश्च हन् शब्दः इति। वृत्रहन् इत्यादौ हन् शब्दः अर्थवान्, प्लीहन् इत्यादौ हन् शब्दः निरर्थकः। इदानीं प्रतिलक्ष्यं लक्षणोपप्लवः अथवा प्रतिलक्ष्यं लक्षणस्य आवृत्तिः इति न्यायेन यावन्तः हन् शब्दाः सन्ति तावत् संख्याकतया इन्हन् पूषार्यम्णांशौ इति सूत्रम् आवर्तते। तत्र अर्थवतः हन् शब्दस्य कृते आवृत्ते इन्हन् इति सूत्रे हन् पदं तदन्तं बोधयति। तथा च वृत्रहणौ वृत्रहणः इत्यादौ इन्हन् पूषार्यम्णांशौ इति सूत्रेण उपधादीर्घ नियमः अर्थात् निषेधः तत्र प्रवर्तते। यः निरर्थकः हन् शब्दः तदर्थम् आवृत्ते इन्हन् पूषार्यम्णांशौ इति सूत्रे हन् शब्दः तदन्तं न बोधयति। अतः प्लीहानौ प्लीहानः इत्यादौ इन्हन् इति उपधा दीर्घनिषेधः दीर्घनियमः न प्रवर्तते। अतः तत्र सर्वनामस्थाने च सम्बुद्धौ इति उपधा दीर्घः भवत्येव। इत्युक्ते अत्र तदर्थम् आवृत्ते सूत्रे तदन्तविधिर्न भवति इत्यस्य कोऽर्थः, वस्तुतः तदर्थं सूत्रस्य आवृत्तिरेव न भवति इति गूढार्थः। अयमेव अर्थः येन विधिस्तदन्तस्य इति सूत्रे भाष्ये अलैव अनर्थकेन नान्येन अनर्थकेन अल्भिन्नेन अनर्थकेन अल् समुदायरूपेण हन् इत्यादिना तदन्तविधिः इति वक्तव्यम्। अलैव अनर्थकेन नान्येन अनर्थकेन इति वक्तव्यम् इत्यादिना अयमेव अंशः भाष्ये उक्तः। ततः भाष्ये उक्तम् अनिनस्मन् ग्रहणानि च अनिनस्मन् ग्रहणान्यर्थवता चानर्थकेन च तदन्तविधिं प्रयोजयन्ति इति। तत्र पूर्वोक्त संदर्भ परिशीलनेन ज्ञायते अन् इन् अस् मन् रूप विशेषणानि अर्थवन्ति वा निरर्थकानि वा भवन्तु उभयरूपाण्यपि तानि तदन्तं बोधयन्ति। अथवा
तदन्तसम्बन्धिकार्यं प्राप्नुवन्ति इति। तथा च अलैवानर्थकेन नान्येन अनर्थकेन इति वक्तव्यम् इति पूर्ववार्तिकस्य प्रतिप्रसवभूता इयं वचनरूपेण पठिता परिभाषा। अन् इन् अस् मन् ग्रहणेषु अल् समुदायरूपत्वेपि अनर्थकत्वेपि तदन्तविधिः भवति इति अस्य भाष्यसन्दर्भस्य अर्थः। एतावत्पर्यन्तम् अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन च इति परिभाषायाः विषये केचन विषयाः अस्माभिः ज्ञाताः। परिभाषास्थपदानां विग्रहादिप्रदर्शनपूर्वकं परिभाषार्थः ज्ञातः, परिभाषार्थः वर्णितः। किमर्थम् एषा परिभाषा स्वीकृता अस्मिन् शास्त्रे, अस्याः परिभाषायाः उदाहरणानि कानि, इणश्रीध्वं लुङ्लिटां धोङ्गातिथि सूत्रे अङ्गग्रहणेन ज्ञापितेन अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः अनित्यत्वेन सिद्धा इयं परिभाषा इति पराचां मतं। तत्सूत्रे अङ्गग्रहणम् अर्थवद्ग्रहणपरिभाषायाः अनित्यतां ज्ञापयितुं न प्रभवति इति, अतः इयं परिभाषा वाचनिक्येव इति। इयं परिभाषा येन विधिरिति सूत्रे भाष्यवार्तिकयोः उपनिबद्धा इति। एतत् प्रसंगेन अन्ये च केचन विषयाः अस्माभिः अवगताः इति एतावता अत्र उपसंहरामि।